हरिः ॐ ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसाधनं श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अथ कृष्णयजुर्वेदीय तैत्तिरीय ब्राह्मणे तृतीयाष्टके चतुर्थप्रपाठकः पुरुषमेधः। हरिः ॐ। ब्रह्मणे ब्राह्मणमालभते क्षत्राय राजन्यं मरुद्भ्यो वैश्यं तपसे शूद्रं तमसे तस्करं नारकाय वीरहणं पाप्मने क्लीबम् आक्रयाय योगूं कामाय पुग्गुश्चलूं अतिकृष्टाय मागधं गीताय सूतं वृत्ताय शैलूषं धर्माय सभाचरं नर्माय रेभं नरिष्ठायै भीमलं हसाय कारिम् आनन्दाय स्त्रीशखं प्रमुदे कुमारी पुत्रं मेधायै रथकारं धैर्याय तक्षाणं श्रमाय कौलालं मायायै कार्मारं रूपाय मणिकारं शुभे वपं शरव्याय इषुकारं हेत्यै धन्वकारं कर्मणे ज्याकारं दिष्टाय रज्जुसर्गं भृत्यवे मृगयुम् अन्तकाय श्वनितं सन्धये जारं गेहायोपपतिं निर्वृत्यै परिभित्तम् आर्त्यै परिविविधानम् अराध्यै दिधिशूपतिं पवित्राय भिषजं प्रज्ञानाय नक्षत्रधर्षं निष्कृत्यै पेशस्कारीं बलायोपदां वर्णायानूरुधं नदीभ्यः पौञ्जिष्टं वृक्षिकाभ्यो नैषादं पुरुषव्याघ्राय दुर्मदं प्रयुध्य उन्मत्तं गन्धर्वाप्सराभ्यो व्रात्यं सर्पदेव जनेभ्यो प्रतिपदम् अवेभ्यः कितवं हिर्यताया अकितवं पिशाचेभ्यो बिदलकारं यातु धानेभ्यः कण्टककारम् उत्सादेभ्यः कुब्जं प्रमुदे वामनं द्वार्भ्यः श्रामं स्वप्नायान्धम् अधर्माय बधिरं संज्ञानाय स्मरकारीं प्रकामोद्यायोपसदम् आशिक्षायै प्रश्निनम् उपशिक्षाय अभिप्रश्निनं मर्यादायै प्रश्नविभाकं रत्यैस्तेन हृदयं वैरहत्याय पिशुनं विवित्यै क्षत्तारम् औपद्रष्टाय संग्रहीतारं बलायानुचरं भूम्ने परिष्कन्दं प्रियाय प्रियवादिनं अरिष्ट्या अश्वसादं मेधाय वासः पल्पूलीं प्रकामाय रजयित्रीं भायैदार्वाहारं प्रभाया आग्नेन्दं नाकस्य पृष्ठायाभिषेक्तारं भ्रद्नस्य भिष्टपाय पात्रनिर्णेगं देवलोकाय पेसितारं मनुष्यलोकाय प्रकरितारं सर्वेभ्यो लोकेभ्य उपसेक्तारम् अवर्त्यैवधायोपमन्थितारम् सुभर्गाय लोकाय भागदुघं परिशिष्टाय नाकाय परिवेष्टारम् अर्मेभ्यो हस्तिपं जवाया आश्वपं पुष्ट्यै गोपालं तेजसे जपालं वीर्याय विपालं इरायै कीनाशं कीलालाय सुराकारं भद्राय गृहपं श्रेयसे वित्तधम् अध्यक्षायानुक्षत्तारं मन्यवे यस्तापं क्रोधाय निसरं शोकायाभिसरम् उत्कूलविकूलाभ्यां त्रिस्थिनं योगाय योक्तारं क्षेमाय विमोक्तारं वपुषे मानस्कृतं शीलायाञ्जनीकारं निर्वृत्यै कोशकारीं यमायासूम्
यं यैयमसूम् अथर्वभ्यो वतोकां संवत्सराय पर्यारिणीं परिवत्सरायाविजाताम् इदावत्सरायापस्कध्वरीम् इद्वत्सरायातीत्वरीं वत्सराय विजर्जरां संवत्सराय पलिक्नीं वनाय वनपम् अन्यतोरण्याय दावपम् सरोभ्यो धैवरं वेसन्ताभ्यो दास्यम् उपस्थावरीभ्यो वैन्दम् ज्वलाभ्यः शौष्कलं पार्याय कैवर्तम् अवार्याय मार्गारं तीर्थेभ्य आम्दं विषमेभ्यो मैनालं स्वनेभ्यः पर्णकं गुहाभ्यः किरातं सानुभ्यो जम्बकं पर्वतेभ्यः किं पूरुषं प्रतिश्रुत्काय ऋतुलं घोषाय भषम् अन्ताय बहुवादिनम् अनन्ताय मूकं महसे वीणावादं क्रोशाय तूणवध्मम् आक्रन्दाय दुन्दुभ्याघातम् अवरस्पराय शङ्खध्मम् ऋभुभ्यो जिनसन्धायं साध्येभ्यश्चर्मम्णम् भीभत्सायै पौल्कसं भूत्यै जागरणम् अभूत्यै स्वपनं तुलायै वाणिजं वर्णाय हिरण्यकारं विश्वेभ्यो देवेभ्यः सिद्मलं पश्चाद्दोषाय ग्लावं हृत्यै जनवादिनम् व्यर्ध्या अपगल्भं सगुंसराय प्रच्छिदं हसाय पुग्गुश्चलूमा लभते वीणावादं गणकं गीताय यादशेषाबुल्यां नर्माय भद्रवतीं तूणवध्मं ग्रामण्यं पाणिसङ्घातं नृत्ताय मोदायानुक्रोशकम् आनन्दाय तलवम् अक्षराजाय कितवं कृताय सभाविनं त्रेताय आदिनवदर्शं द्वापराय बहिस्सदं कलये सभास्थाणुं दुष्कृताय चरकाचार्यम् अध्वने ब्रह्मचारिणं पिशाचेभ्यः शैलगं पिपासायै गोव्यच्छं निर्वृत्यै गोघातं क्षुधे गोविकर्तं क्षुतृष्णाभ्यां तं योगां विकृन्तं मागुं संभिक्षमाण उपतिष्ठते भूम्यै पीठसर्पिणमालभते अग्नये गुंसलं वायवे चाण्डालम् अन्तरिक्षाय वगुंसनर्तिनं दिवे खलतिं सूर्याय हर्यक्षं चन्द्रमसे मिर्मिरं नक्षत्रेभ्यः किलासम् अन्ने शुक्लं पिङ्गळं रात्रियै कृष्णं पिङ्गाक्षं वाचे पुरुषमालभते प्राणमपानं व्यानमुदानगुं समानं तान् वायवे सूर्याय चक्षुरालभते मनश्चन्द्रमसे दिग्भ्यः श्रोत्रं प्रजापतये पुरुषम् अथैतानरूपेभ्य आलभते अतिह्रस्वमतिदीर्घम् अतिकृशमत्यगुंसलम् अतिशुक्लमतिकृष्णम् अतिश्लक्ष्णमतिलोमशम् अतिकिरीटमतिदन्तुरम् अतिमिर्मिरमतिमेमिषम् आशायै जामिं प्रतीक्षायै कुमारीम् ब्रह्मणे गीताय श्रमाय सन्धये नदीभ्य उत्सादेभ्य ऋत्यै भाया अर्मेभ्यो मन्यवे यम्यै दश दश सरोभ्यो द्वादश प्रतिश्रुत्कायै बीभत्सायै दश दश हसाय सप्ताक्ष राजाय त्रयोदश भूम्यै दश वाचे षडथ नवैकान्न विगुंसतिः ब्रह्मणे यम्यै नवदश ब्रह्मणे कुमारीं हरिः ओं तत्सत्।